हुब्बळ्ळि जनाः वीराः वा वीराः वा हुब्बळ्ळि जनाः अपि वीराः अनन्तरं कार्कणि वीराः सन्ति वा वीराः एव सर्वे वीराः नीताः वा नीताः वा जनाः बल्लारि जनाः शूराः वा वीराः अन्यत् प्रश्नः नास्ति अस्माकं स्थानं कथं पृच्छतु अतः सर्वे वीराः भवन्तु तद्विषये वीराः वा आहत्य वर्गं कष्टमध्ये एव वयं कुर्वन्तः स्मः अतः सहकारस्तु आवश्यकः अस्ति उद्घाटन भाषणानन्तरं पुनः अग्रिमसूचनाः भविष्यन्ति शिक्षणात्मकचिन्तनम् एवमस्ति गणत्रये शिक्षणं भवति ये इदानीमेव सम्भाषणसमर्थाः सन्ति अन्यान् पाठयितुं सज्जाः भवन्ति तादृशानां कृते एकः गणः पुनः संस्कृतवर्गेषु इतः पूर्वं भागं स्वीकृतवन्तः सम्भाषणस्य आरम्भः अभवत् किञ्चित् संस्कृतं पठितवन्तः तादृशानाम् एकः गणः ज्ञातं वा द्वितीयः गणः पुनः तृतीयः एकः गणः नूतनानां वयोभेदतः न भवति गणः संस्कृते अस्माकम् एतदवलम्ब्य गणः भवति ज्ञातं वा एकः प्रशिक्षणगणः तत्र भाषाशिक्षणं न भवति प्रशिक्षणगणे शिबिरं कथं चालनीयम् इत्येव शिक्षणं भवति किञ्चित् भाषाशिक्षणं भवति अतः तत्र यदि अन्यः गच्छति लाभः न भवति यः इदानीमेव भाषां जानाति सम्भाषणं पाठयितुम् इच्छति संस्कृतस्य प्रसारकार्यं सर्वत्र भवेत् अहमपि किञ्चित् कार्यं करोमि संस्कृतस्य सम्भाषणं पाठयामि अग्रे इति ये इच्छन्ति तादृशाः तस्मिन् गणे भवन्ति तादृशः एकः गणः तत्र भाषाशिक्षणम् अधिकं न भवति अतः ये भाषाशिक्षणमेव इच्छन्ति ते अत्र मध्यमगणः यः भवति तस्मिन् गणे भवेयुः द्वितीयगणः तत्र ये किञ्चित् जानन्ति पूर्वं शिबिरं प्रविष्टवन्तः सम्भाषणसामर्थ्यम् अधिकं नास्ति तादृशाः तस्मिन् गणे भवन्ति नूतनाः संस्कृतं न पठितवान् तादृशाः नूतनाः सन्ति चेत् तृतीयगणे भवन्ति ज्ञातं वा एवं गणत्रयं गणशिक्षकत्रयम् एतत् सर्वं चिन्तितमस्ति व्यवस्थादृष्ट्या चन्द्रशेखरमहोदयः अत्र अव्यवस्थायां सत्यामपि प्रयत्नेन व्यवस्थादृष्ट्या आनयति बलात् रथः कुत्रचित् दक्षिणतः गच्छति चेत् पुनः आनयन्ति किल तथा सः सूत्रधारी अस्ति व्यवस्थासूत्रधारी शिक्षणसूत्रधारीरीत्या अस्माकं कुमारः अपि अस्ति अत्र अहं कः इति प्रश्नः भवति अहं केवलं संस्कृत उन्मत्तः वर्गः चालनीयः कुत्र वालिपर्वते जय इति आगतवान् अहम् आह्वानं कृतवान् आगतवन्तः इतः परं मिलित्वा हसित्वा एवं जीवनं करणीयमस्ति एतस्मिन् परिसरः उत्तमः मम मनसि विचारः एवमस्ति हम्पी क्षेत्रमस्ति हम्पी तु विजयनगरस्य सुवर्णसाम्राज्यमेव तत्र अस्ति द्रष्टुं योग्यमस्ति प्रातःकालतः सायं पर्यन्तम् अस्माकं वर्गपरतया एवं तत्र गमनमपि अस्ति विरूपाक्षदेवालयस्य भोजनव्यवस्था अपि तस्मिन् दिने भविष्यति अस्माकं सौभाग्यं तथा व्यवस्था कृता अस्ति पुनः आनेगुन्दी अपि बहु मुख्या अस्ति अत्र पंपासरोवरः अस्ति शबरी जपं कृतवती किल सा गुहा अस्ति पुरतः एकः विशालः सरोवरः अस्ति इदानीं तु पुष्पम् एवं विकसत् अस्ति तत्र कमलपुष्पम् इदानीम् अद्य प्रभाते दृष्ट्वा आगतवान् श्वेतकमलानि एवं दृश्यते शताधिकपुष्पाणि तत्र विकसितानि सन्ति पुनः समग्रसरोवरे कमलपत्राणि सर्वदा वेदान्ते बहूनि उदाहरणानि यच्छन्ति कमलपत्रमिवाम्भसा कृष्णः अपि वदति कमलपत्रे यदि जलं स्थापयति स्पर्शः एव न भवति एवं संस्कृतशिबिरार्थिनाम् उपरि वृष्टिः एव भवति कष्टस्य तथापि स्पर्शः एव न भवेत् तादृशशिक्षणदृष्ट्यापि पंपासरोवरस्य कमलपत्राणां दर्शनभाग्यं कल्पितवन्तः वयम् अद्य एव तत् सौभाग्यं भवेत् तदपि पश्यामः तत्सर्वं दृष्ट्वा किं स्मरणीयं कमलपत्रमिवाम्भसा कमलपत्रम् इत्युक्ते कमलद एले एतत् इतोपि विस्तरेण वदामि अम्भ इत्युक्ते कः किम् अम्भः जलम् इत्यर्थः अम्भः कमलपत्रम् अम्भसा कथं व्यवहारं करोति पेजावर स्वामिनाम् एकम् उत्तमम् उदाहरणम् अस्ति
पनसफलं भक्षयन्ति किल हलसिनहण्णु भक्षयामः उद्घाट्य तदा यदि तैलं पूर्वमेव न लेपयन्ति किं भवति हस्ते मेण निर्यासः भवति सर्वत्र एवं परस्परं न शक्यते एव तथैव क्षालयितुमपि न शक्यते परन्तु आरम्भे एव तैलं यदि लेपयामः निर्यासस्य स्पर्शे एव न भवति सन्तोषेण आम्रफलं भक्षयितुं शक्नुमः निद्रां कृतवती वा इति परीक्षां कृतवान् एषा निद्रां न कृतवती जागरूकता अस्ति बौद्धिकजागरूकता अस्ति अन्ये सर्वे निद्रायां सन्ति उत्तमम् एवं पनसफलस्य भक्षणात् पूर्वं यथा तैलं लेपयित्वा पृशन्ति तथैव प्रपञ्चं तथा अस्माभिः अनुभोक्तव्यः प्रपञ्चः अनुभोक्तव्यः इति वदन्ति इदानीं वयम् अत्र भवामः कष्टस्य परिज्ञानमेव न भवेत् तत्र एका कला अस्ति तादृशकलां बोधयामि पद्मपत्रमिवाम्भसा पद्मपत्रं यथा जलेन सह स्पर्शमेव न करोति जले एव अस्ति सत्यं वा न पुनः जले स्थित्वापि जलेन सह संलग्नं न भवति पत्रं पुनः तत्र अधोभागे केसरु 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 पङ्कः बहु पङ्कः तादृशपङ्के किं विकसति सुन्दरं पुष्पं सामान्यपुष्पं न लक्ष्मीः तस्याः आसनं कृतवती तादृशं सुन्दरं पुष्पं बहु रमणीयं पुष्पं भवति एवं अत्र एकैकः अपि कमलपुष्पमिव चिन्तयेत् कमलपत्रमिव चिन्तयेत् कमलसस्यमिव चिन्तयेत् परितः भवतु नाम कष्टानि परन्तु आनन्दमेव उत्पादयामि ज्ञातं वा साध्यं वा साध्यम् अर्थः भवति वा मम दृष्ट्या बहु मुख्य अंशः एषः किञ्चित् अनुवादं करोतु भो अर्धं ज्ञातवन्तः बालाः न ज्ञातवन्तः मानसिकसिद्धतां कुर्मः किं भवति आहत्य सन्तोषः मुख्यः सन्तोषः सर्वदा मानसिकः कष्टपरम्परा अस्ति चेदपि मानसिकशान्तिः मानसिकसन्तोलनं कष्ट एतत् सर्वं सन्तोषः समाधानं सर्वं न गच्छति मानसिकबलम् अवलम्ब्य अस्ति यदि वयं कष्टमेव चिन्तयामः अयो सोपानानि समाप्तं मानसिकबलम् अर्धं कुष्ठं भवति नष्टं भवति अयो जलमेव नास्ति पुनः अर्धं जलं भवति पुनः आहारं यच्छति अयो एवं चिन्तयन्ति जीवनम् अग्रेपि जीवनं सुखमयं न भवति किं जीवने केवलम् अमृतवर्षं शीलं अमृतधारा एव भवति वा जीवने कष्टानि आगच्छन्त्येव कष्टं सुखमस्ति चेदेव जीवनम् एतस्य सर्वस्यापि क्षीरे शर्करा संयोजनमिव कष्टानि आगच्छन्तु जीवनस्य साक्षात्कारः भवति इति भावयन्तु एवं सर्वं रामकृष्ण केवलं हवा उडियुವುದು करोति इति संतोषेण जीवामः यत्र कुत्रापि चन्द्रशेखर पातयतु वयं तु आनन्देन भवामः चन्द्रशेखर भवान् यत्र कुत्रापि पातयतु कष्टपर्वते एव पातयतु चन्द्रशेखर भवान् कष्टपर्वते एव पातयतु कठिनशिलायाः उपरि वा शाययतु बिन्दु बिन्दुरूपेण जलं पानार्थं ददातु वयं तु न गणयामः गुहायां वा शयनं कृत्वा वयं संस्कृतं पठामः सत्यं वा न वा उत्तमगुहाः अपि सन्ति अत्र दर्शयामि आगच्छन्तु उत्तमः तथापि व्यवस्था दृष्ट्या किञ्चित् सः पश्यति तस्य सहकारं दद्मः